अहम विजय कुमार मिश्र रमेश्वरलता संस्कृत महाविद्यालयस्य व्याकरण विभागीयः सहायक प्राचार्यः। अद्य प्रौढमनोरमा ग्रंथस्य परिभाषा प्रकरणस्य प्रथमसूत्रात् अध्ययनं प्रचलिष्यति। अत्र बहवः प्रश्नाः तावत् विचारणीयाः सन्ति। तेषु प्रश्नेषु यथाक्रमेण शास्त्रकारेण समाधानं दीयते। तं समाधानं स्वीकृत्य अतः यथाशास्त्रं प्रतिपादनं क्रियते मया। इको गुणवृद्धि सूत्रमिदं षड्विधेषु सूत्रेषु कीदृक् सूत्रम् इति तु प्रथमः प्रश्नः। इकः इति तु षष्ठन्तः तथा गुणवृद्धि गुणश्च वृद्धिश्च इति गुणवृद्धि प्रथमायाः द्विवचनैक रूपम् उच्यते। टीकाकारेण व्याख्याकारेण च यत् इकः इति षष्ठन्तानुकरणक प्रथमान्तं पदम्। तर्हि षष्ठन्तानुकरणक प्रथमान्त पदम् इक पदेन साकं गुणवृद्धि अपि प्रथमान्तमेव पदम्। अतः समानविभक्तिक निर्देशः अत्र वर्तते। सूत्रमिदं संज्ञासूत्रं, विधिसूत्रम्, अधिकारसूत्रम् अथवा परिभाषासूत्रम्। नास्तीदं संज्ञासूत्रम्। तस्य यत् कारणं तत् तु वृत्ति अवलोकनानन्तरमेव ज्ञायते। यदि संज्ञासूत्रं भवेत् तर्हि गुणवृद्धि शब्दानाम् अनुवर्तनमेव तावत् अत्र न भवेत्। यतोहि वृत्तौ दृश्यते यत् गुणवृद्धि शब्दाभ्यां गुणवृद्धि विधीयेते, तत्र इका इति षष्ठन्तं पदम् उपदिष्टते। अनेन ज्ञायते यत् नास्तीदं संज्ञासूत्रम्। पुनः विधिसूत्र अपि न संभवो वर्तते। यतोहि अनेन सूत्रेण न तावत् गुण तथा वृद्धि विधानं भवति। अतः गुणवृद्धि विधायकेदं नास्तीदं सूत्रम्। अतः विधिसूत्रमपि नास्ति। गुणवृद्धि विधानस्य कृते बहूनि सूत्राणि तावत् सूत्रकारैः प्रणीतानि। अतः संज्ञासूत्रमपि न, विधिसूत्रमपि न, अधिकारसूत्रं भवतु। अधिकारसूत्रम् अपि न, तस्मिन् विषये
भैरवमिश्रेण उच्यते स्वकीय टीकायां यत् इको गुणवृद्धि सूत्रा अनन्तरं न धातुलोपार्ध धातुके इति सूत्रं पठितं सूत्रकारेण। तर्हि न धातुलोपार्ध धातुके अत्र न इति कथं स्वतन्त्ररूपेण प्रयुक्तम्? न अस्य पदस्य स्वातन्त्र्येण प्रयोगवशात् नेदम् अधिकारपरकेदं सूत्रम् जस्य विश्लेषणम् अनन्तरमपि भविष्यति। पुनः अत्र अस्ति एको प्रश्नः यत् विरुद्धविभक्तिनिर्देशात् संज्ञा सूत्रस्थले समानविभक्तिक निर्देशः करणीयः भवति। अत्र विरुद्धविभक्तिनिर्देशबलात् प्रतीयते यत् नेदं संज्ञापरकेदं सूत्रम्। कथं विरुद्धविभक्तिनिर्देशम् अत्र दृश्यते? तत्र यत् कारणं प्रस्तूयते यत् षष्ठ्यन्तानुकरणात्मकम् इकः इति प्रथमान्तं पदम् गुणवृद्धि प्रथमायाः द्विवचनस्य रूपं। तर्हि समानविभक्तिनिर्देशः एव तावत् दृश्यते, न विरुद्धविभक्तिनिर्देशः। किन्तु अस्ति अत्र विरुद्धविभक्तिनिर्देशः। कथं? यतोहि इक् इति पदस्य ग्रहणं यस्मात् कारणात् सूत्रकारेण कृतं तत्र प्रथमान्तरूपेण इक् पदस्य ग्रहणे सति दोषो भविष्यति। अर्थात् गुणवृद्धि प्रथमायाः द्विवचनस्य रूपं सत्यं, परन्तु षष्ठ्यन्तानुकरणक प्रथमान्तपदं यत् इक् इति वर्तते तत्तु षष्ठ्यर्थकः एव तावत् ज्ञेयः। अतएव नास्ति इदं संज्ञासूत्रम्। जानीमः एव यत् परिशेषात् परिभाषा सूत्रमिदं। परिभाषा सूत्रे प्रायः 4 पदानि संग्रहीतानि भवन्ति, यथा यत्र तत्र विधीयते उपतिष्ठते। अत्रापि गुणवृद्धि शब्दाभ्यां यत्र अस्ति, गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयते अपि अस्ति, तत्रापि अस्ति। इकः इति षष्ठ्यन्तं पदम् उपतिष्ठते। षष्ठ्यन्तं पदम् उपतिष्ठते अस्य पदस्यापि अत्र तु प्रयोगः वर्तते। अर्थात् परिभाषा स्थले यत्र तत्र विधीयते उपतिष्ठते एषु शब्देषु व्यवहारो प्रायः भवत्येव। अस्ति तावत् अपरः प्रश्नः यत् गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयते तत्र इका इति षष्ठ्यन्तं पदम् उपतिष्ठते। गुण इति तु एका संज्ञा, वृद्धिरपि एका संज्ञा। गुणशब्देन पदेङ्गुण,
वृद्धि संज्ञया आद ऐच, अर्थात अ ए ओ एते इमे वर्णाः गुणसंज्ञकाः, आ ऐ औ वृद्धिसंज्ञकाः। तर्हि त्यदादीनामः दिव औत्, त्यदादीनामः अस्मिन् सूत्रे षष्ठी विभक्त्या निर्देशो दीयते सूत्रकारेण। तर्हि त्यदादीनामः अनेन अत्वं भवति। दिव औत् इत्यनेन दिवः अस्य औत् आदेशो भवति। तर्हि त्यदादीनामः सूत्रेण जत् विधीयमानः अकारः दिव औत् इत्यनेन विधीयमानः ज औत्, तत्र विसङ्गतिः घटते। कथं विसङ्गति? तस्य कारणं वर्तते यत् अयं विधीयमानः अकारः इकः इति स्थाने एव भवतु, अयं विधीयमानः औकारः औत् तपरकरणेन तावत् विधीयमानो वर्तते। औकारः अलोन्त्य परिभाषया अन्त्य अलः स्थाने एव भवति, किन्तु इको गुणवृद्धि परिभाषा बलात् तावत् इकस्थाने एव तावत् प्राप्स्यति। तर्हि इदम् इत्यत्र तत् इत्यत्र नास्ति इक इति पदम्। दिव औत् इत्यत्र अलोन्त्य परिभाषायाः अलोन्त्य परिभाषायाः तावत् उल्लङ्घनं नियमस्य भविष्यति अनया परिभाषया। अस्मिन् स्थले तु विसङ्गतिः वर्तते एव। एतदर्थम् अत्र उच्यते भट्टोजिदीक्षितेन मूले यत् इको गुणवृद्धि शब्दाभ्याम् इति। एतच्च पूर्वसूत्राभ्यां गुणवृद्धि पदे अनुवर्त्य गुणो वृद्धि इति जे गुणवृद्धि इति योजनया लभ्यते। अर्थात गुण शब्देन जह विहितः गुणः, वृद्धि शब्देन जह विहितः जह विहितः विहितः वृद्धिः, गुणवृद्ध्योः अस्मिन् सूत्रे अनुवर्तनम् आवश्यकम्। अर्थात अदेङ्गुणः अत्रतः गुण इत्यस्य ग्रहणम् अनुवर्तनम्, वृद्धिरादैच् इत्यतः वृद्धि इति पदस्य ग्रहणं भवति। अनुवर्तनवशात् गुणेन विधीयमानः यः गुणः वृद्ध्या विधीयमाना या वृद्धिः एतादृशः अर्थः अत्र जायते इति तु योजनया एव लभ्यते। व्याख्यानवशात् एव तावत् एवं समीचीनं दृश्यते। तेनेह एतदर्थम् उच्यते दीक्षितजी महोदयेन यत् दिव औत् द्यौः त्यदादीनामः अत्र न तावत् इको गुणवृद्धि सूत्रस्य
प्रवृत्तिः भवति अर्थात तदादिनामः सूत्रे दिवौत् सूत्रे तस्मात् कारणात् सः इति पदम् अपि सिद्ध्यति इमम् अपि पदं सिद्ध्यति। पुनः आगच्छति प्रश्नः यत् अनुवर्तन परकयोः गुणवृद्ध्योः कीदृशः अर्थः अत्र गृह्यते। स्वरूप परकस्य अर्थः अथवा अर्थपरकस्य अर्थः। यदि गुण इति स्वरूपं शब्दस्य शब्दसंज्ञा नियमात् यदि गृह्यते तर्हि गुण इति गुण इति पदस्य ग्रहणं स्वरूपरूपेण भविष्यति। वृद्धि इति पदस्य ग्रहणं स्वरूपवशादेव तावत् भविष्यति। अर्थदृष्ट्या यदि भवेत् तर्हि अकारोऽपि ग्रहीतुं शक्यते, औकारोऽपि तावत् ग्रहीतुं शक्यते। तदर्थम् अत्र तु स्वरूपपरकस्य गुणवृद्धिशब्दस्यैव ग्रहणं तावत् युक्तम्। स्वरूपं शब्दस्य शब्दसंज्ञा अस्य सूत्रस्य यः नियमः स नियमः तु नित्यः अपि अनित्यः अपि। तर्हि अत्र तु स्वरूपपरकस्य गुणवृद्धि शब्दः ताभ्यां शब्दाभ्यां यत्र विधीयमानः गुणः भविष्यति, वृद्धिशब्दाभ्यां यत्र वृद्धिः विधीयमाना भविष्यति, तादृशः अर्थः एव अत्र उपयुज्यते। अत्र कारणं भाष्य व्याख्याकारेण दीयते यत् तथा सुप्तिगन्तं पदम् अस्मिन् सूत्रे पदं तु एकः शब्दः। अस्य पदशब्दस्य अनुवर्तनं स्वादिष्व सर्वनामस्थाने सूत्रे भवति। अनुवर्तनपरकः यः पदशब्दः स पदशब्दस्तु स्वादिष्व सर्वनामस्थाने अत्र स्वरूपपरकात्मकः एव तावत् विज्ञायते, न तावत् अर्थरूपात्मक रूपेण। आक्षेपोऽपि अत्र तावत् कर्तुं शक्यते यत् अयं नियमः न सर्वत्र युज्यते, न सर्वत्र घटते। यथा बहुगणवतुदति संख्या, अनेन सूत्रेण संज्ञा विधीयते। पुनः दति च, तत्र तु संख्या शब्दस्य अनुवर्तनं भवति। तथा अनन्तरं सूत्रार्थो भवति किं तत् दत्यन्ता संख्या षट् संज्ञा स्यात्। दत्यन्ता संख्या षट् संज्ञा स्यात्। तो अत्र तु यः अनुवर्तनरूपात्मकः संख्या शब्दः स शब्दस्तु नास्ति स्वरूपवाचकः, अर्थवाचकः एव। अतः सर्वत्र स्वरूपपरकस्य एव नियमः भवति
एतादृक् कथनं न संगच्छते। तर्हि अत्र तु व्यभिचारः जायते, दृश्यते। व्यभिचारं वारणम् अत्यावश्यकम्। तस्य कृते तु नियमः क्रियते यत् संज्ञा शास्त्रातिरिक्तशास्त्रे अनुवृत्तपदानां स्वरूपपरकत्वम्, अर्थात संज्ञा शास्त्रातिरिक्त स्थले जेषां पदानां संग्रहणं भविष्यति, अनुवर्तनं भविष्यति, तानि पदानि स्वरूपपरकम् एव भविष्यन्ति, न तु अर्थपरकेतम्। अनेन नियमेन व्यभिचारस्य वारणम् अपि तावत् भवति। व्यभिचारं वारणाय संज्ञाशास्त्रातिरिक्तशास्त्रे अनुवृत्तपदानां स्वरूपपरकत्वम् इति तु युक्तं कथनमेव तावत् वर्तते। एतदर्थम् उच्यते शब्दरत्ने योजनया इति। यद्यपि तदनुवृत्त्यैव सिद्धे सामर्थ्यात् शब्दव्यापाराश्रयेण लभ्यते मूलोक्तार्थः, तथापि मंदबुद्धि साधारण्येन स्फुटत्वाय एवं उक्तम स इति। अर्थात यदि यह उक्तार्थे गुणवृद्धिपदयोः अनुवर्तमानयोर्लक्षणा आश्रियते तदा न धातु इति उत्तरसूत्रयोः पुनः अर्थान्तरे अकारादिमात्रे लक्षण आश्रयनीया इति गौरवं स्यात्। अतो लाघवाय अस्मिन् सूत्रे तयोः अनुवृत्त्या योजनाकल्पनमेव युक्तम् इति बोध्यम्। अयं भावः यथा पूर्वमेव उक्तम् अदेङ्गुण सूत्रात् गुणशब्दस्य अनुवर्तनं, प्रादेश सूत्रात् वृद्धिपदस्य ग्रहणम् अनुवर्तनम्। अनुवर्तन रूपात्मकं यत् गुणपदं वृद्धिपदं वा तेन संज्ञी इत्यस्यैव ज्ञानं भवति। अर्थात संज्ञी रूपात्मकमेव पदं नास्ति। अयं संज्ञापरकेदं, यतोहि तत्र संज्ञा तु संज्ञिपरकेदं, गुण इति पदं, वृद्धिरिति पदं। पुनश्च इको गुणवृद्धि सूत्रे प्रयुक्तं गुणवृद्धि पदं स्वरूप परकेदमेव पदं। तर्हि अत्र गुणवृद्धि ग्रहणं व्यर्थम्। संज्ञी रूपा स्वरूपात्मकस्य गुणवृद्धि पदस्य यदि ग्रहणम् एव यदि भवेत् तर्हि अनुवर्तने नैव तावत् संभविष्यति। कथं स्वातन्त्र्यरूपेण शब्दस्य अत्र व्यवहारः सूत्रकारेण कृतः। अस्य प्रश्नस्य समाधाने उच्यते यत् गुणवृद्धिग्रहणसामर्थ्यात् सूत्रघटक गुणपदस्य लक्षणया अर्थः जायते। कीदृशः अर्थः जायते यत् गुणपदावच्छिन्न विधेयता प्रयोजक
गुणपरकः भविष्यति। तथैव वृद्धिपदावच्छिन्न विधेयता प्रयोजक वृद्धिपरको भविष्यति। अतः उभयोः त्यदादीनामः दिवौत् सूत्रयोः विधीयमानः जः आकारः औकारो वा औत् इति स अत्वावच्छिन्न विधेयता प्रयोजक तथा औत्वावच्छिन्न विधेयता प्रयोजक अकारः औकारो वा। अतः नास्ति अत्र संशयः। पुनः